स्नानानन्तरमाचमनभ्य वस्त्राभिमुविदा कुमारनाथमलगणार्थं मुष्टान् समर्प्यन् दिव्यपरिमलगन्धान्तारयुक्तागन्धस्याभरे हरिद्राकुमुदपुष्पमालिकान् सन्धार्य सुगन्धपुष्पैः सम्पूज्यन् ॐ सोम ईशानमदानवदस्पुष्पग्रां नवोरतिर्मामुदिं सतिमुतिर्हां धर्म ईं सर्वं हुं श्रीर्मैन्दर्मास्त्राय नमः। दक्षिणवर्धन्यां ॐ ह्रीं देवते वल्यासवनः वल्लिमूर्ते नमः वल्लये नमः। उत्तरवर्धन्यां ॐ ह्रीं देवसेना नमः देवसेनामूर्ते नमः देवसेना ये नमः पिडक्तिस्ताय ॐ ह्रीं पिडक्त्यास नमः पिडक्तिमूर्ते नमः पिडक्ति नमः। गोपालगोदात्मनाथ भगवान् ॐ ईशानमूर्धादिभ्यो ईशान जगद्वादिभ्यो नमः। द्वितीया प्रणये महा।